वामकरेवे विविधं वहन्तं शैलां परेशं खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे जलदकुण्डलमाञ्जनेयं पद्मरागमविकुण्डलत्विषा पाटलीकृतकपोलमस्तकं देव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् ओद्यादित्यशङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोरभ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छो दशास्यो करमर्दनम् उद्वदीक्षरकोदण्डं हनुमन्तं चिन्तयेत् स्फटिकाभां स्वर्णकान्तेन्दुभुजां चक्रताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे वामकरेवे विविधं वहन्तं शैलां परेशं खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे जलदकुण्डलमाञ्जनेयं पद्मरागमविकुण्डलत्विषा पाटलीकृतकपोलमस्तकं देव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् ओद्यादित्यशङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोरभ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छो दशास्यो करमर्दनम् उद्वदीक्षरकोदण्डं हनुमन्तं चिन्तयेत् स्फटिकाभां स्वर्णकान्तेन्दुभुजां चक्रताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे वामकरेवे विविधं वहन्तं शैलां परेशं खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे जलदकुण्डलमाञ्जनेयं पद्मरागमविकुण्डलत्विषा पाटलीकृतकपोलमस्तकं देव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् ओद्यादित्यशङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोरभ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छो दशास्यो करमर्दनम्
उद्वदीक्षवकोदण्डं हनुमन्तं चिन्तयेत् स्फटिकाभां स्वर्णकान्तेन्दुभुजां चक्रताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजां हरिं भजे वामकरेवे विविधां वहन्तं शैलां परेशं खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे जलदकुण्डलमाञ्जनेयं पद्मरागमविकुण्डलत्विषा पाटलीकृतकपोलमस्तकं देव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् ओद्यादित्यसङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छो दशास्यो करमर्दनम् उद्वदीक्षवकोदण्डं हनुमन्तं चिन्तयेत् स्फटिकाभां स्वर्णकान्तेन्दुभुजां चक्रताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजां हरिं भजे वामकरेवे विविधां वहन्तं शैलां परेशं खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे जलदकुण्डलमाञ्जनेयं पद्मरागमविकुण्डलत्विषा पाटलीकृतकपोलमस्तकं देव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् ओद्यादित्यसङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छो दशास्यो करमर्दनम् उद्वदीक्षवकोदण्डं हनुमन्तं चिन्तयेत् स्फटिकाभां स्वर्णकान्तेन्दुभुजां चक्रताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजां हरिं भजे वामकरेवे विविधां वहन्तं शैलां परेशं खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे जलदकुण्डलमाञ्जनेयं पद्मरागमविकुण्डलत्विषा पाटलीकृतकपोलमस्तकं देव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् ओद्यादित्यसङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं
श्रीरामहृदयानन्दं भक्तकल्पमहीवुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छो दशास्यो करमर्दनम् उद्वदीक्षकोदण्डं हनुमन्तं चिन्तयेत् स्फटिकाभां स्वर्णकान्तेन्दुभुजां चक्रताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे वामकरे विविधं वहन्तं शैलां परेशं खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे जलदकुण्डलमाञ्जनेयं पद्मरागमविकुण्डलत्विषा पाटलीकृतकपोलमस्तकं देव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् ओद्यादित्यसङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीवुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छो दशास्यो करमर्दनम् उद्वदीक्षकोदण्डं हनुमन्तं चिन्तयेत् स्फटिकाभां स्वर्णकान्तेन्दुभुजां चक्रताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे वामकरे विविधं वहन्तं शैलां परेशं खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे जलदकुण्डलमाञ्जनेयं पद्मरागमविकुण्डलत्विषा पाटलीकृतकपोलमस्तकं देव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् ओद्यादित्यसङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीवुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छो दशास्यो करमर्दनम् उद्वदीक्षकोदण्डं हनुमन्तं चिन्तयेत् स्फटिकाभां स्वर्णकान्तेन्दुभुजां चक्रताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे वामकरे विविधं वहन्तं शैलां परेशं खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे जलदकुण्डलमाञ्जनेयं पद्मरागमविकुण्डलत्विषा पाटलीकृतकपोलमस्तकं
देव्य हेमकदलीवनान्तवे भावयामि पवमाननन्दनाम् ओद्यादित्यसङ्कासमुदावभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये-मारुतात्मजम् वामहस्ते महाकृच्छो दशास्यो करमर्दनम् उद्वदीक्षरकोदण्डं हनुमन्तं चिन्तयेत् स्फटिकाभां स्वर्णकान्तेन्दुभुजां चक्रताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजां हरिं भजे वामकरेवे विविधां वहन्तं शैलां परेशं खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलदकुण्डलमाञ्जनेयं पद्मरागमविकुण्डलत्विषा पाटलीकृतकपोलमस्तकं देव्य हेमकदलीवनान्तवे भावयामि पवमाननन्दनाम् ओद्यादित्यसङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये-मारुतात्मजम् वामहस्ते महाकृच्छो दशास्यो करमर्दनम् उद्वदीक्षरकोदण्डं हनुमन्तं चिन्तयेत् स्फटिकाभां स्वर्णकान्तेन्दुभुजां चक्रताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजां हरिं भजे वामकरेवे विविधां वहन्तं शैलां परेशं खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलदकुण्डलमाञ्जनेयं पद्मरागमविकुण्डलत्विषा पाटलीकृतकपोलमस्तकं देव्य हेमकदलीवनान्तवे भावयामि पवमाननन्दनाम् ओद्यादित्यसङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये-मारुतात्मजम् वामहस्ते महाकृच्छो दशास्यो करमर्दनम् उद्वदीक्षरकोदण्डं हनुमन्तं चिन्तयेत् स्फटिकाभां स्वर्णकान्तेन्दुभुजां चक्रताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजां हरिं भजे वामकरेवे विविधां वहन्तं शैलां परेशं खलहारटङ्कं
ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलदकुण्डलमाञ्जनेयं पद्मरागमविकुण्डलत्विषा पाटलीकृतकपोलमस्तकं देव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यादित्यसङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये-मारुतात्मजम् वामहस्ते महाकृच्छो दशास्यो करमर्दनम् उद्वदीक्षरकोदण्डं हनुमन्तं चिन्तयेत् स्फटिकाभां स्वर्णकान्तेन्दुभुजां चक्रताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजां हरिं भजे वामकरे विविधं वहन्तं शैलां परेशं खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलदकुण्डलमाञ्जनेयं पद्मरागमविकुण्डलत्विषा पाटलीकृतकपोलमस्तकं देव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यादित्यसङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये-मारुतात्मजम् वामहस्ते महाकृच्छो दशास्यो करमर्दनम् उद्वदीक्षरकोदण्डं हनुमन्तं चिन्तयेत् स्फटिकाभां स्वर्णकान्तेन्दुभुजां चक्रताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजां हरिं भजे वामकरे विविधं वहन्तं शैलां परेशं खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलदकुण्डलमाञ्जनेयं पद्मरागमविकुण्डलत्विषा पाटलीकृतकपोलमस्तकं देव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यादित्यसङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये-मारुतात्मजम् वामहस्ते महाकृच्छो दशास्यो करमर्दनम् उद्वदीक्षरकोदण्डं हनुमन्तं चिन्तयेत् स्फटिकाभां स्वर्णकान्तेन्दुभुजां चक्रताञ्जलिं
कुण्डलद्वयसंशोभिमुखाम्भोजं हविं भजे वामकरेवे विविधं वहन्तं शैलां परेशं खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलदकुण्डलमाञ्जनेयं पद्मरागमविकुण्डलत्विषा पाटलीकृतकपोलमस्तकं देव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् ओद्यादित्यसङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये वामहस्ते महाकृच्छो दशास्यो करमर्दनम् उद्दीक्षकोदण्डं हनुमन्तं चिन्तयेत् स्फटिकाभां स्वर्णकान्तेन्दुभुजां चक्रताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हविं भजे वामकरेवे विविधं वहन्तं शैलां परेशं खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलदकुण्डलमाञ्जनेयं पद्मरागमविकुण्डलत्विषा पाटलीकृतकपोलमस्तकं देव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् ओद्यादित्यसङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छो दशास्यो करमर्दनम् उद्दीक्षकोदण्डं हनुमन्तं चिन्तयेत् स्फटिकाभां स्वर्णकान्तेन्दुभुजां चक्रताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हविं भजे वामकरेवे विविधं वहन्तं शैलां परेशं खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलदकुण्डलमाञ्जनेयं पद्मरागमविकुण्डलत्विषा पाटलीकृतकपोलमस्तकं देव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् ओद्यादित्यसङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम्
वामहस्ते महाक्वच्छो दशास्यो कवमर्दनम् उद्वदीक्षमकोदण्डं हनुमन्तं चिन्तयेत् स्फटिकाभां स्वर्णकान्तेन्दुभुजां चक्रताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे।